अंदर की नमस्कार भक्ति संगीता स्वागत ना पेर शारदा कामेश्वरी श्रीमात्रे नमः गुरवे नमः महागणाधिपतये नमः विश्वेश्वरविरूपाक्षविश्वरूप सदाशिव शरणं भवभूते स करुणाकरशङ्करहरसिंभो महादेव विश्वे शिवशंकसर्वात्मा नीलकंठ नमोस्त नीलकंठ नमोस्त नीलकंठ कृता शिवानंद लहरी अमितमुदमृतं मुहुर्दुहन्तिं विमलभवत्पदगोष्ठमावसन्ति सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेका जडता पशुत कलङ्कितं कुटिलचरत्वं नास्ति मयि देवशम्भो देवास्ति यदि राजमौळे भवदभरणस्य नास्मि किं पात्रम् रहसी रहसी स्वतंत्रबुद सुलभ प्रसन्नमूर्तिगणित फलदायक प्रभुर्मे जगदधिको रो अस्ति